दशमस्कन्धः अथ सप्ततितमोऽध्यायः 74th chapter रागं भूपालम्। श्रीशुक उवाच एवं युधिष्ठिरो राजा जरासन्दवदं विभोः कृष्णस्य चानुभावं तं श्रुत्वा प्रीतस्तमब्रवीत्। युधिष्ठिर उवाच ये स्युः त्रैलोक्यगुरवः सर्वे लोकमहेश्वराः वहन्ति दुर्लभं लब्ध्वा शिरसैवानुशासनम् स भवानरविन्दाक्षः दीनानामीशमानिनाम् दत्तेऽनुशासनम् भूमन् तत् विडम्बनम् न हि एकस्याद्वितीयस्य ब्रह्मणः परमात्मनः कर्मभिर्वर्धते तेजः हसते च यथा रवेः न वेते चितभक्तानाममाहम् इति माधव त्वम् तवेति च नानाधीः पशूनामिव वैकृता। श्रीशुक उवाच इत्युक्त्वा यज्ञिने काले वव्रे युक्तान् स ऋत्विजः कृष्णानुमोदितः पार्थो ब्राह्मणान् ब्रह्मवादिनः द्वैपायनो भरद्वाजः सुमन्तुर्गौतमोऽसितः वसिष्ठः च्यवनः कण्वः मैत्रेयः कवशस्त्रितः विश्वामित्रो वामदेवः सुमतिर्जैमिनिः क्रतुः पैलः पराशरो गर्गः वैशम्पायन एव च अथर्वा कश्यपो धौम्यः रामो भार्गव आसुरिः वीतिहोत्रो मतुच्छन्दा वीरसेनः कृतव्रणः उपहूतास्तथा चान्ये द्रोणभीष्मकृपादयः धृतराष्ट्रः सखसुतः विदुरश्च महामतिः ब्राह्मणाः क्षत्रिया वैश्याः शूद्राः यज्ञदृक्षवः तत्रेयुः सर्वराजानो राज्ञा प्रकृतयो नृप ततस्ते देवयजनम् ब्राह्मणाः स्वर्णलाङ्गलैः कृष्ट्वा तत्र यथान्नायम् दीक्षयाञ्चक्रे नृपम् हैमाखिलोपकरणावरुणस्य यथा पुरा इन्द्रादयो लोकपाला विरिञ्च भवसंयुताः सगनाः सिद्धगन्धर्वा विद्याधर महोरगाः मुनयः यक्षरक्षांसि खग किन्नरचारणाः राजानश्च समाहूता राजपत्यश्च सर्वजः राजसूयम् समीयुस्म राज्ञः पाण्डुसुतस्य वै मेनीरे कृष्णभक्तस्य सूपपन्नम् अविस्पिताः याजयन् महाराजम् याचकादेव वर्चसः राजसूयेन विधिवते प्राचेतसमित्मिवात्मराः सौत्ये हन्यवनीपालो याचकान् सतसस्पतीन् अपूजयन् महाभागान् एतावत्सु समागितः सदस्याग्रहार्हणार्घम् वै विमृश्यन्तः सभासदः नाद्य गच्छन्नैकात्यात् सह देवस्तथा ब्रवीत् अर्हतीः अच्युतस्वैष्ट्यम् भगवान् सत्त्वताम् पतिः एष वै देवता सर्वादेशकालधनादयः यदात्मकमिदम् विश्वम् क्रतवश्च यदात्मकाः अक्तिराहुतयो मन्त्राः साङ्ख्यम् योगश्च यत्परः एक एव अद्वितीयोऽसौ एतदाप्यमिदम् जगत् आत्मना आत्माश्रयसभ्याः सृजत्यवति हन्त्यजः विविधानीह कर्माणि जनयन् यदवेक्षया ईयते यदयम् सर्वः श्रेयो धर्मादिरक्षणम् तस्मात् कृष्णाय मकते ध्रियताम् परमार्हणम् एवम् चेत् सर्वभूतानाम् आत्मनश्चार्हणम् भवेत् सर्वभूतात्मभूताय कृष्णाय अनन्यदर्शिने देयम् शान्ताय पूर्णाय दत्तस्य अनन्त्यमिच्छता इत्युक्त्वा सह देवोऽभूत् तूष्णीम् कृष्णानुभाववित् तच्छ्रुत्वा दुष्टुवः सर्वे साधु साधु इति सत्तमाः श्रुत्वा द्विजेरितम् राजा ज्ञात्वा हार्दम् सभासदा समर्हयत् ऋषिकेशम् प्रीतः प्रणयविह्वलः तत्पादावनित्यापः शिरसा लोकपावनीः सभार्यः सानुजामत्यः सकुटुम्बो वहन्मुदा वासोऽपि पीतकौशेयैः भूषणैश्च महाधनैः अर्हयित्वाश्रुपूर्णाक्षोणाशकत्समवेक्षितुम् इत्थम् सभाजितम् वीक्ष्य सर्वे प्राञ्जलयो जनाः नमो जयेति नेमुस्तुम् निपेतः पुष्पवृष्टयः इत्थम् निशम्यतमघोषसुतस्वपीठात् उत्थाय कृष्णगुणवर्णन जातमन्युः उक्षिप्य बाहुमिदमाह सदस्यन्येषि संश्रावयन् भगवते परुषान्यभीतः ईशो दुरत्यय काल इति सत्यवती श्रुतः श्रुतिः वृद्धानामवियद्बुद्धिः बालवाक्ये विविद्यते यूयम् पात्रविदाम् श्रेष्ठा मामन्त्वम् बालभाषितम्
सदसस्पतयः सर्वे कृष्णो यत्सन्मतोर्हणे तयो विद्याव्रतधरान् ज्ञानविध्वस्तकल्मषान् परमर्षीन् ब्रह्मनिष्ठान् लोकपालयींश्च पूजितान् सदस्पतीन् अतिक्रम्य गोपालः कुलपांसलः यथा काकः पुरोडाशं सपर्यां कथमर्हति वर्णाश्रमकुलापेतः सर्व धर्मबहिष्कृतः स्वैरवर्ती गुणैर्हीनः सपर्यां कथमर्हति ययाति नैषां हि कुलं शप्तं सद्भिर्बहिष्कृतं वृतापानरथं शश्वते सपर्यां कथमर्हति ब्रह्मर्षि सेवितान् देशान् त्वैते ब्रह्मवर्चसं समुद्रं दुर्गमाश्रित्य बाधन्ते तस्य वः प्रजाः एवम् अधीन्यभद्राणि बभाषे नष्टमङ्गलः न उवाच किञ्चित् भगवान् यथा सिंहः शिवारुतम् भगवन्निन्दनं श्रुत्वा दुस्सहं तत्सभासदः कर्णोऽपि दायिर्जग्मुः शपन्तश्चेदीपं वृषा निन्दां भगवतः शृण्वन् तत्परस्य जनस्य वा ततो नापेति यस्तोऽपि यात्यतः सुकृताच्युतः ततः पाण्डुसुता क्रुद्धा मत्स्यकैकयसञ्जयाः उदायुधा समुत्तस्तुः शिशुपालजिकांसवः ततश्चैद्यस्तु असम्भ्रान्तो जगृहे कट्कचन्मनीये वर्षयन् कृष्णपक्षे यान् राज्ञः सदसि भारत तावद् उत्थाय भगवान् स्वान् निवार्य स्वयं वृषा शिरक्षुरान्तचक्रेण जहारः पततो रिपोः शब्दः कोलाहलोऽप्यासीते शिशुपाले हते महान् तस्यानुयायिनो भूपादुद्रुवुर्जीवितैषिणः चैद्यदेहोतितं ज्योतिः वासुदेवमुपाविशत् पश्यतां सर्वभूतानामुल्केव भुवि खर्च्युता जन्मत्रयानुगुणित वैरसंरब्धया धिया ध्यायन्तन्मयतां यातो भावो हि भवकारणं मृत्तिभ्यः ससदस्येभ्यो दक्षिणां विपुला मदात् सर्वान् सम्पूज्य विधिवते चक्रे अवभृतमेकराट् साधयित्वा कुतुं राज्ञः कृष्णो योगेश्वरेश्वरः उवास कतिचिन्मासान् सुहृद्भिः अभियाचितः ततो नृत्याप्य राजानम् अनिच्छन्तमपीश्वरः ययुः सभार्यः सामात्यः स्फुरं देवकीशतः वर्णितं नृपाख्यानं मया ते बहुविस्तरं वैकुण्ठवासिनोर्जन्म विप्रशापात् पुनः पुनः राजसूयावभृत्येन सातो राजा युधिष्ठिरः ब्रह्मक्षत्रसभा मध्ये शुभे सुरराडिव राज्ञा सभाजिता सर्वे सुरमानवखेचराः कृष्णं क्रतुं च शंसन्तः सुधामान्ययुर्मुदा दुर्योधनमृते पापं कलिं कुरुकुलामयम् यो न सेहे श्रियं स्फीतां दृष्ट्वा पाण्डुसुतस्य ताम् य इदं कीर्तये दृष्टोः कर्म चैद्यवदादिकम् राजभोक्षं विभावितानं च सर्वपापैः प्रमुच्यते इति श्रीमद्भागवते महापुराणे पारमहंस्यं संहितायां दशमस्कन्धे उत्तरार्धे शिशुपालवधो नाम चतुःसप्ततितमोऽध्यायः। श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। प्रेमिकेन्द्र सद्गुरुनाथ महाराज की जय।